अम्बा शाम्भवी चन्द्रमौलिर्बला पर्णा उमा पार्वती काली हेमवती शिवा त्रिनयनी कात्यायनी भैरवी सावित्री नवयौवना शुभकरी साम्राज्यलक्ष्मीप्रदा चेद्रूपी परदेवता भगवती श्रीराजराजेश्वरी। अम्बा मोहिनी देवता त्रिभुवनी आनन्दसन्दायिनी वाणी पल्लव पाणि वेणुमुरली गानप्रिया लोलिनी कल्याणी उडुराजबिम्बवदना धूम्राक्षसंहारिणी चेद्रूपी परदेवता भगवती श्रीराजराजेश्वरी। अम्बानूपुररत्नकङ्कणधरी केयूरहारावली जाते चम्पकवैजयन्ती लहरी ग्रेवेयकैरार्जिता वीणा वेणुविनोदमण्डितकरा वीरासने संस्थिता चेद्रूपी परदेवता भगवती श्रीराजराजेश्वरी। अम्बा रौद्रिणी भद्रकाली बगला ज्वालामुखी वैष्णवे ब्रह्माणी त्रिपुरान्तके सुरनुता दैदीप्यमानोज्ज्वला चामुण्डाश्रितराक्षपोषजननी दाक्षायणी पल्लवी चेद्रूपे परदेवता भगवती श्रीराजराजेश्वरी। अम्बाशूलधनुकुशाङ्कुशधरी अर्धेन्दुबिम्बाधरी वाराही मधुकैटभप्रशमनी वाणी रमा सेविता मल्लाद्यासुरमूकदैत्यमथनी माहेश्वरी अम्बिका चेद्रूपे परदेवता भगवती श्रीराजराजेश्वरी। अम्बा सृष्टिविनाशपालन करी आर्या विसंशोभिता गायत्री प्रणवाक्षरामृतरसः पूर्णानुसन्धिकृता। ओङ्कारी विनुता सुतार्चितपदा उद्दण्डदैत्यापहा चेद्रूपे परदेवता भगवती श्रीराजराजेश्वरी अम्बा शाश्वत आगमादिविनुता आर्या महादेवता या ब्रह्मादिपिपीलिकान्तजननी या वै जगन्मोहिनी या पञ्चप्रणवादिरेफजननी या चित्कला मालिनी चेद्रूपे परदेवता भगवती श्रीराजराजेश्वरी अम्बा पालितभक्तराजदनिशम् अम्बाष्टकं या पठेत् अम्बालोककटाक्षवीशललितं चैश्वर्यमव्याहतम् अम्बा पावनमन्त्रराजपठना दन्ते च मोक्षप्रदा चेद्रूपे परदेवता भगवती श्रीराजराजेश्वरी अम्बा शाम्भवी चन्द्रमौलिर्बला पर्णा उमा पार्वती काली हेमवती शिवा त्रिनयनी कात्यायनी भैरवी सावित्री नवयौवना शुभकरी साम्राज्यलक्ष्मीप्रदा चेद्रोऽपि परदेवता भगवती श्रीराजराजेश्वरी अम्बा मोहिनी देवता त्रिभुवनी आनन्दसन्दायिनी वाणी पल्लवपाणि वेणुमुरली गानप्रिया लोलिनी कल्याणी उडुराजबिम्बवदना धूम्राक्षसंहारिणी चेद्रोऽपि परदेवता भगवती श्रीराजराजेश्वरी अम्बानूपुररत्नकङ्कणधरी केयूरहारावली जाते चम्पकवैजयन्ती लहरी ग्रेवेयकैरार्जिता वीणा वेणुविनोदमण्डितकरा वीरासने संस्थिता चेद्रोऽपि परदेवता भगवती श्रीराजराजेश्वरी। अम्बा रौद्रिणी भद्रकाली बगला ज्वालामुखी वैष्णवे ब्रह्माणी त्रिपुरान्तके शूरनुता दैदीप्यमानोज्ज्वला चामुण्डाश्रितराक्षपोषजननी दाक्षायणी पल्लवी चेद्रूपे परदेवता भगवती श्रीराजराजेश्वरी अम्बाशूलधनुकुशाङ्कुशधरी अर्धेन्दुबिम्बाधरी वाराही मधुकैटभप्रशमनी वाणी रमा सेविता मल्लाद्यासुरमूकदैत्यमथनी माहेश्वरी अम्बिका चेद्रूपे परदेवता भगवती श्रीराजराजेश्वरी अम्बा सृष्टिविनाशपालनकरी आर्या विसंशोभिता गायत्री प्रणवाक्षरामृतरसः पूर्णानुसन्धिकृता ओंकारी विनुता सुतार्चितपदा उद्दण्डदैत्यापहा चेद्रूपे परदेवता भगवती श्रीराजराजेश्वरी अम्बा शाश्वत आगमादिविनुता आर्या महादेवता या ब्रह्मादिपिपीलिकान्तजननी या वै जगन्मोहिनी या पञ्चप्रणवादिरेफजननी या चित्कला मालिनी चेद्रूपे परदेवता भगवती श्रीराजराजेश्वरी अम्बा पालितभक्तराजदनिशम् अम्बाष्टकं या पठेत् अम्बालोककटाक्षवीशललितं चैश्वर्यमव्याहतम् अम्बा पावनमन्त्रराजपठना दन्ते च मोक्षप्रदा चेद्रूपे परदेवता भगवती श्रीराजराजेश्वरी अम्बा शाम्भवी चन्द्रमौलिर्बला पर्णा उमा पार्वती काली हेमवती शिवा त्रिनयनी कात्यायनी भैरवी सावित्री नवयौवना शुभकरी। साम्राज्यलक्ष्मीप्रदा चेद्रोऽपि परदेवता भगवती श्रीराजराजेश्वरी। अम्बा मोहिनी देवता त्रिभुवनी आनन्दसन्दायिनी वाणी पल्लव पाणि वेणुमुरली गानप्रिया लोलिनी कल्याणी उडुराजबिम्बवदना धूम्राक्षसंहारिणी चेद्रोऽपि परदेवता भगवती श्रीराजराजेश्वरी। अम्बानूपुररत्नकङ्कणधरी केयूरहारावली जाते चम्पकवैजयन्ती लहरी ग्रेवेयकैरार्जिता वीणा वेणुविनोदमण्डितकरा वीरासने संस्थिता चेद्रोऽपि परदेवता भगवती श्रीराजराजेश्वरी। अम्बा रौद्रिणी भद्रकाली बगला ज्वालामुखी वैष्णवे ब्रह्माणी त्रिपुरान्तके सुरनुता दैदीप्यमानोज्ज्वला चामुण्डाश्रितराक्षपोषजननी दाक्षायणी पल्लवी चेद्रोऽपि परदेवता भगवती श्रीराजराजेश्वरी। अम्बाशूलधनुकुशाङ्कुशधरी अर्धेन्दुबिम्बाधरी वाराही मधुकैटभप्रशमनी वाणी रमासेविता मल्लाद्यासुरमूकदैत्यमथनी माहेश्वरी अम्बिका चेद्रोऽपि परदेवता भगवती श्रीराजराजेश्वरी। अम्बा सृष्टिविनाशपालनकरी आर्या विसंशोभिता गायत्री प्रणवाक्षरामृतरसः पूर्णानुसन्धिकृता ओंकारी विनुता सुतार्चितपदा उद्दण्डदैत्यापहा चेद्रोऽपि परदेवता भगवती श्रीराजराजेश्वरी। अम्बा शाश्वत आगमादिविनुता आर्या महादेवता या ब्रह्मादिपिपीलिकान्तजननी या वै जगन्मोहिनी या पञ्चप्रणवादिरेफजननी या चित्कला मालिनी चिद्रूपे परदेवता भगवती श्रीराजराजेश्वरी अम्बा पालितभक्तराजदनिशम् अम्बाष्टकं या पठेत् अम्बालोककटाक्षवीशललितं चैश्वर्यमव्याहतम् अम्बा पावनमन्त्रराजपठना दन्ते च मोक्षप्रदा चिद्रूपे परदेवता भगवती श्रीराजराजेश्वरी अम्बा शाम्भवी चन्द्रमौलिर्बला पर्णा उमा पार्वती काली हेमवती शिवा त्रिनयनी कात्यायनी भैरवी सावित्री नवयौवना शुभकरी साम्राज्यलक्ष्मीप्रदा चेद्रोपी परदेवता भगवती श्रीराजराजेश्वरी अम्बा मोहिनी देवता त्रिभुवनी आनन्दसन्दायिनी वाणी पल्लवपाणि वेणुमुरली गानप्रिया लोलिनी कल्याणी उडुराजबिम्बवदना धूम्राक्षसंहारिणी चेद्रूपी परदेवता भगवती श्रीराजराजेश्वरी अम्बानूपुररत्नकङ्कणधरी केयूरहारावली जाते चम्पकवैजयन्ती लहरी ग्रेवेयकैरार्जिता वीणा वेणुविनोदमण्डितकरा वीरासने संस्थिता चेद्रूपी परदेवता भगवती श्रीराजराजेश्वरी अम्बा रौद्रिणी भद्रकाली बगला ज्वालामुखी वैष्णवे ब्रह्माणी त्रिपुरान्तके शूरनुता दैदीप्यमानोज्ज्वला चामुण्डाश्रितराक्षपोषजननी दाक्षायणी पल्लवी। चेद्रूपे परदेवता भगवती श्रीराजराजेश्वरी अम्बाशूलधनुकुशाङ्कुशधरी अर्धेन्दुबिम्बाधरी वाराही मधुकैटभप्रशमनी वाणी रमा सेविता मल्लाद्यासुरमूकदैत्यमथनी माहेश्वरी अम्बिका चेद्रूपे परदेवता भगवती श्रीराजराजेश्वरी अम्बा सृष्टिविनाशपालन करी आर्या विसंशोभिता गायत्री प्रणवाक्षरामृतरसः पूर्णानुसन्धिकृता ओंकारी विनुता सुतार्चितपदा उद्दण्डदैत्यापहा चेद्रूपे परदेवता भगवती श्रीराजराजेश्वरी अम्बा शाश्वत आगमादिविनुता आर्या महादेवता या ब्रह्मादिपिपीलिकान्तजननी या वै जगन्मोहिनी या पञ्चप्रणवादिरेफजननी या चित्कला मालिनी चेद्रूपे परदेवता भगवती श्रीराजराजेश्वरी अम्बा पालितभक्तराजदनिशम् अम्बाष्टकं या पठेत् अम्बालोककटाक्षवीशललितं चैश्वर्यमव्याहतम् अम्बा पावनमन्त्रराजपठना दन्ते च मोक्षप्रदा चेद्रूपे परदेवता भगवती श्रीराजराजेश्वरी अम्बा शाम्भवी चन्द्रमौलिर्बला पर्णा उमा पार्वती काली हेमवती शिवा त्रिनयनी कात्यायनी भैरवी सावित्री नवयौवना शुभकरी साम्राज्यलक्ष्मीप्रदा चेद्रोऽपि परदेवता भगवती श्रीराजराजेश्वरी अम्बा मोहिनी देवता त्रिभुवनी आनन्दसन्दायिनी वाणी पल्लवपाणि वेणुमुरली। मुरली गानप्रिया लोलिनी कल्याणी उडुराजबिम्बवदना धूम्राक्षसंहारिणी चेद्रूपी परदेवता भगवती श्रीराजराजेश्वरी अम्बानूपुररत्नकङ्कणधरी केयूरहारावली जाते चम्पकवैजयन्ती लहरी ग्रेवेयकैरार्जिता वीणा वेणुविनोदमण्डितकरा वीरासने संस्थिता चेद्रूपी परदेवता भगवती श्रीराजराजेश्वरी अम्बारौद्रिणी भद्रकाली बगला ज्वालामुखी वैष्णवे ब्रह्माणी त्रिपुरान्तके शूरनुता दैदीप्यमानोज्ज्वला चामुण्डाश्रितराक्षपोषजननी दाक्षायणी पल्लवी चेद्रूपे परदेवता भगवती श्रीराजराजेश्वरी अम्बाशूलधनुकुशाङ्कुशधरी अर्धेन्दुबिम्बाधरी वाराही मधुकैटभप्रशमनी वाणी रमा सेविता मल्लाद्यासुरमूकदैत्यमथनी माहेश्वरी अम्बिका चेद्रूपे परदेवता भगवती श्रीराजराजेश्वरी अम्बा सृष्टिविनाशपालनकरी आर्या विसंशोभिता गायत्री प्रणवाक्षरामृतरसः पूर्णानुसन्धिकृता ओंकारी विनुता सुतार्चितपदा उद्दण्डदैत्यापहा चेद्रूपे परदेवता भगवती श्रीराजराजेश्वरी अम्बा शाश्वत आगमादिविनुता आर्या महादेवता या ब्रह्मादिपिपीलिकान्तजननी या वै जगन्मोहिनी या पञ्चप्रणवादिरेफजननी या चित्कला मालिनी चेद्रूपे परदेवता भगवती श्रीराजराजेश्वरी। अम्बा पालित भक्तराजदनिशम् अम्बाष्टकं या पठेत् अम्बालोककटाक्षविशललितं चैश्वर्यमव्याहतम् अम्बा पावनमन्त्रराजपठना दन्ते च मोक्षप्रदा चेद्रूपे परदेवता भगवती श्रीराजराजेश्वरी।